अथ अष्टाविंशः सर्गः अस्त्रसंहारग्रहणं प्रतिगृह्य ततोऽस्त्राणि प्रहृष्टावदनः शुचिः गच्छन्नेव च काकुत्स्थो विश्वामित्रवथाब्रवीत् गृहीतास्त्रोऽस्मि भगवन् दुराधर्षः अस्त्राणां त्वहमिच्छामि संहारं मुनिपुङ्गव एवं ब्रुवति काकुत्स्थे विश्वामित्रो महामतिः संहारान्व्याजहाराथा धृतिमान् सुव्रतः शुचिः सत्यवन्तं सत्यकीर्तिं दृष्टं रभसमेव च प्रतिहारतरं पराग्मुखं लक्ष्याविवौ चैव दृढनाभासुनाभकौ दशाक्षशतवक्त्रौ च दशशीर्षशतोदरौ पद्मनाभमहानाभौ दुन्दुनाभस्वनाभकौ ज्योतिषं कृशनं चैव नैरास्याविमलाबुभौ योगन्धरविनिद्रौ च दैत्यप्रमथनौ तथा शुचिर्बाहुर्महाबाहुर्निष्कुलिर्विरुचिस्तथा सार्चीमाली धृतिमाली वृत्तिमान् रुचिरस्तथा पित्र्यं सौमनसं चैव विधोतामकरावुभौ करवीरकरं चैव धनधान्यौ च राघव कामरूपं कामरुचिं मावरणं तथा जृम्भकं सर्पनाभं च सन्धानावरणौ तथा कृशाश्वातनयान् रामाभास्वरान् कामरूपिणः प्रतीच्छा मम भद्रं ते पात्राभूतोऽसि राघव बाढमित्येव काकुत्स्था प्रहृष्टेनान्तरात्मना दिव्या भास्वरदेहाश्च मूर्तिमन्तः सुखप्रदाः केचिदङ्गारसदृशाः केचिद्धूमोपमास्तथा चन्द्रार्कासदृशाः केचित् प्राह्वाञ्जलिपुटास्तथा रामं प्राञ्जलयो भूत्वा ब्रुवन् मधुरभाषिणः इमे स्मा नरशार्दूला शाधी किं करवामते मानसाः कार्यकालेषु साहाय्यं मे करिष्यथ गम्यतामिति तानाः यथेष्टं रघुनन्दनः अथ ते राममामन्त्र्य कृत्वा चापि प्रदक्षिणम् एवमस्त्विति काकुत्स्थामुक्त्वा जग्मुर्यथागतं स च तान् राघवो ज्ञात्वा विश्वामित्रं महामुनिं गच्छन्नेवाथ मधुरं कृष्णं वचनमब्रवीत् किं वेतन्मेघसङ्काशं पर्वतस्याविदूरतः वृक्षाषण्डविमिवा भाति परं कौतूहलं हि मे दर्शनीयं मृगाकीर्णं मनोहरमतीव च नानाप्रकारैः शकुनैः वल्गुनादैरलङ्कृतं निःसृता मुनिश्रेष्ठा कान्तारद्रोमहर्षणात् अनया त्ववगच्छामि देशस्य सुखवत्तया सर्वं मेषं स भगवन् कस्याश्रमपदं त्विमदं सम्प्राप्ता यत्र ते पापा ब्रह्मज्ञा दुष्टचारिणः तव यज्ञस्य विघ्नाय दुरात्मानो महामुने भगवंस्तस्य को देशः सा यत्र तव याज्ञिकी रक्षितव्या क्रिया ब्रह्मन्मया वध्याश्च राक्षसाः एतत् सर्वं मुनिश्रेष्ठा श्रोतुमिच्छामि सुव्रता। ओम तत्सदिति श्रीमद् रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे अस्त्रसंहारग्रहणं नाम अष्टाविंशः सर्गः अथ एकोनविंशः सर्गः सिद्धाश्रमः अथ तस्य प्रमेयस्य तद्वनं परिपृच्छतः विश्वामित्रो महातेजा व्याख्यातोमुपचक्रमे इह रामा महाबाहो विष्णुर्देववरः प्रभुः वर्षाणि सुबहूनीह तथा युगशतानि च तपश्चरणयोगार्थमुज्वासा सुमहातपाः एषः पूर्वाश्रमो रामा वामनस्य महात्मनः सिद्धाश्रम इति ख्यातः सिद्धो ह्यत्र महातपाः एतस्मिन्नेव काले तो राजा वैरोच निर्बलिः
निर्जित्यादैवतगणान् सेन्द्रां च समरुद्गणान् कारयामास तद्राज्यं त्रिषु लोकेषु विश्रुतः यज्ञं चकार सुमहान् सुरेन्द्रो महाबलः बलेस्तु यजमानस्य देवासाग्निपुरोगमाः समागम्य स्वयं चैव विष्णुमुचुरिहाश्रमे बलिर्वैरोचनीर्विष्णो यजते यज्ञमुत्तमम् असमाप्ते कृतौ तस्मिन् स्वकार्यामभिपद्यतां ये चैनामभिवर्तन्ते याचितारायितस्ततः यच्छयत्रा यथा वच्छा सर्वं तेभ्यः प्रयच्छति सत्त्वं सुरहितार्थाय मायायोगमुपागतः वामनत्वं गतो विष्णो कुरु कल्याणमुत्तमम् एतस्मिन्नन्तरे रामा काश्यपोऽग्निसमप्रभः आदित्या सहितो रामा दीप्यमान इवोजसा देवी सहायो भगवान् दिव्यं वर्षसहस्रकं व्रतं समाप्य वरदं तुष्टावा मधुसूदनं तपोमयं तपोराशिं तपोमूर्तिं तपोधनं तपसा त्वां सुतप्तेन पश्यामि पुरुषोत्तमं शरीरे तव पश्यामि जगत्सर्वमिदं प्रभो त्वमनादिर्निर्देश्यस्त्वामहं शरणं गतः तमुवाच हरिः प्रीतः काश्यपं दुहूतकल्मषं वरं वरय भद्रन्ते वरार्होऽसि मतो मम तच्छ्रुत्वा वचनं तस्या मारीचः काश्यपो ब्रवीत् आदित्या देवतानां च मम चैवानुयाचतः वरं वरद सुप्रीतो दातुमर्हसि सुव्रता पुत्रत्वं गच्छ भगवन्नदित्या मम चानघ भ्राता भवाय वीयास्त्वं शक्रस्यासुरनूसूदन शोकार्तानां तु देवानां साहाय्यं कर्तुमर्हसि अयं सिद्धाश्रमो नाम प्रसादात्ते भविष्यति सिद्धे कर्मणि देवेशा उत्तिष्ठ भगवन्नितः अथ विष्णुर्महातेज आदित्यां समजायत वामनं रूपमास्थाय वैरोचनीम् उपागमत् त्रीन् क्रमानथ भिक्षित्वा प्रतिगृह्य च मेदिनीम् आक्रम्य लोकान् लोकात्मा सर्वलोकहिते रतः महेन्द्रायः पुनः प्रादन्नियम्य बलिमोजसा त्रैलोक्यं समहातेजश्चक्रवशं पुनः तेनैषा पूर्वमाक्रान्ता आश्रमः श्रमनाशनः मयापि भक्त्या तस्यैषा वामनस्योपभुज्यते एतमाश्रम आयान्ति च राक्षसा विघ्नकारिणः अत्र ते पुरुषव्याघ्रा हन्तव्या दुष्टचारिणः अथ गच्छामहे रामा सिद्धाश्रममनुत्तमं तदाश्रमपदं ताता तवाप्येतद् यथा मम इत्युक्त्वा परमप्रीतो गृह्य रामं स लक्ष्मणं प्रविशन्नाश्रमपदं व्यरोचत महामुनिः शिशीवागतनीहारः पुनर्वसु समन्वितः तं दृष्ट्वा मुनयः सर्वे सिद्धाश्रमनिवासिनः उत्पत्त्योत्पत्य सहसा विश्वामित्रमुपूजयन् यथार्हं चक्रिरे पूजां विश्वामित्राय धीमते तथैव राजपुत्राभ्यामकुर्वन्नथितिक्रियां मुहूर्तामिव विश्रान्तौ राजपुत्रावरिन्दमौ प्राञ्जलिमुनिशार्दूलामोचतु रघुनन्दनौ अद्यैव दीक्षां प्रविशा भद्रन्ते मुनिपुङ्गव सिद्धाश्रमोऽयं सिद्धः स्यात् सत्यमस्तो वचस्तव एवमुक्तो महातेज विश्वामित्रो महामुनिः प्रविवेशा तदा दीक्षां नियतो नियतेन्द्रियः कुमारावपि तां रात्रिम् उषित्वा सुसमाहितौ प्रभातकाले चोत्थाय पूर्वां सन्ध्यामुपास्य च स्पृष्टोदकौ शुचिजप्यं समाप्य नियमेन च हुताग्निहोत्रमासीनं विश्वामित्रमवदनात् स्पृष्टोदकौ शुचिजप्यं समाप्य नियमेन च हुताग्निहोत्रमासीनं विश्वामित्रमवदनात् वन्दताम् इत्याश्रे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे
सिद्धाश्रमो नाम 39 सर्गः।